संस्कृतं पठन्तु, संस्कृतं वदन्तु। महोदयस्य कृपया यत् किमपि भवति अग्रे अहमपि आगमिष्यामि, यदा कदापि समयः मिलिष्यति मार्गदर्शनं स्वीकर्तुं शक्नुमः। संस्कृतं पठन्तु न केवलम्, अपि तु वदन्तु। संस्कृतसम्भाषणम् अवश्यमेव, यतोहि यदि संस्कृतछात्राः संस्कृतेन न वदिष्यन्ति तर्हि के वदिष्यन्ति? द्वितीयम्, अत्र केचन छात्राः कुतूहलं कुर्वन्तः सन्ति वार्तालापं। संस्कृतछात्राणां ये वार्तालापं कुर्वन्ति ते संस्कृतछात्राः न, अन्ये चिन्तयिष्यन्ति एते तु असंस्कृतछात्राः। संस्कृतछात्राः न। संस्कृत इत्युक्ते संस्कृतिः, अस्माकं संस्कृतेः केभ्यः कोऽपि वदति पूर्वं तस्य श्रवणं करोतु। भाषायां चत्वारि सोपानानि सन्ति, पूर्वम् उक्तवान् आसम्। तो सर्वप्रथमं श्रवणमेव भवति, अनन्तरं भाषणं। यदा श्रवणं न करिष्यन्ति चेत् भाषणं कथं भविष्यति? अतः सम्यक्तया शृण्वन्तु, पठन्तु, वदन्तु। धन्यवादः। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।